तु देवानाम् गमनार्थम् तु रक्षताम् कुर्वे कण्ठारवम् तत्र देवदाह्वानलाञ्छनम् सर्वेषामविरोधेन पूजा कर्म समारभेत इति पूतो धृता लोकादेवी त्वम् विष्णुना धृता त्वम् च धारयमाम् देवी पवित्रम् कुरुषायर्द्रस्मार्चितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षोदसागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथयजुर्वेदः सामवेदोऽख्यतर्पणः उदकमासिच्चात् शङ्कम् गन्धाक्षतान्निम् महागणपतिप्रार्थने विनियोगः महागणाधिपतये नमः ॐ सुमुखश्चेकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयात् ते च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्य न जायते सखीनाम् रणम् कृतिर्कृत्सत्यसुष्मा भक्ते चिदापचाराये अस्मान् महागणाधिपतये नमः नामपूजाम् करिष्येत ओत श्रीमन्महागणाधिपतये नमः नामविधिपूजाम् समर्पयामि विराजने च वसुतः श्रीवरदमूर्तये ॐ सिन्दूरारुणविग्रहाम् त्रिनयनाम् माणिक्यमौली स्फुरत् तारानायकशेखराम् स्मितमुखीमापीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रतीम् सौम्याम् रत्नघटस्थरक्तचरणाम् ध्यायेत्परामम्बिकाम् श्रीपादारविन्दयोः पाद्यम् समर्पयामि हस्तेषु अर्घ्यमर्घ्यम् समर्पयामि मुखैः आचमनीयम् समर्पयामि स्नपयामि स्नानम् समर्पयामि मोरसस्तस्य भाजयते हरः उषतीरिव मातरः तस्मा अरङ्गमापवो यस्य क्षयाय जिन्वथा आवो जनयथा जनः श्रीदेवतायै नमः जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीम् मनवगानीम् यस्याम् हिरण्यम् विन्देयम् गावश्वम् पुरुषानहम् अश्वपूर्वाम् रथमद्याम् हस्तिनाथप्रबोधिनीम् श्रियम् देवीमुपक्वये श्रीर्मा देवी जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे सिताम् पद्मवर्णाम् तामिहोपक्वये श्रियम् पशूनाम् रूपमन्यस्य मयि श्रेष्ठयताम् यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपःसृजन्तस्निग्धानि चिक्लीतवसवे गृहे शिशदेवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आर्द्रायकर्णीम् व्यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीम् मनपगानीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योश्वार विन्देयम् पुरुषानहम् वाक्यग्निः तामद्यवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसितरसे नमः प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ सुधायै नमः नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ आदित्यै नमः ॐ नित्यै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कान्तायै नमः ॐ कामाक्ष्यै नमः ॐ कमलसम्भवायै नमः ॐ अनुग्रहप्रदायै नमः ॐ शुद्ध्यै नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः
ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ जयायै नमः ॐ मङ्गलायै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रवनिमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः ॐ भुवनेश्वर्यै नमः ಅಜ್ಜಿಗೆಯೊಳಗಿನ ಬೆಣ್ಣೆಯಂತೆ ಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ ಬಾರಮ್ಮ ನಮ್ಮಮ್ಮ ನೀ ಸೌಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ ಕನಕ ವೃಷ್ಟಿಯ ಕರೆಯುತ್ತ ಬಾರೆ ಮನಕಾಮನೆಯ ಸಿದ್ಧಿಯ ತೋರೆ ಕನಕ ವೃಷ್ಟಿಯ ಕರೆಯುತ್ತ ಬಾರೆ ಮನಕಾಮನೆಯ ಸಿದ್ಧಿಯ ತೋರೆ ಪುತ್ತಳಿ ಗೊಂಬೆ ಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ ಬಾರಮ್ಮ ನಮ್ಮಮ್ಮನಿ ಸೌಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिरग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहु समन्नाशोकपुन्नाकसौगन्धिकलसत्कचा गुरुविन्द्रमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजधनिकस्थलशोभिता मुखचन्द्रकलङ्काभर्गनाभिविशेषका वक्ते भद्रायेयता प्रणदास्मृता या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमस्तस्यै श्री ललिता पराभट्टारिकायै नमो नमः छत्रं धारयामि सामरे बीजयामि सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्तारिणो देवि दुर्गे देवि नमोऽस्तुते आवाहित श्री ललिता पराभट्टारिकायै नमो नमः नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृत्यै भद्रायै नियताः प्रणदास्मताम् आवाहिताभ्यः श्री ललिता पराभट्टारिकायै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै तस्यै नमो नमः देशोऽयं शोभरिता सज्जनाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तो पुत्रिणः सन्तु पौत्रिणः धनाः सदनाः सन्तु जीवेम शतम् ॐ आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसे जायतामास्मिन् राष्ट्रे राजन्यैषव्यः शूरो महारथो जायतान्दोध्रे धेनुर्वोढा नड्वानाशः सप्तः पुरन्धर्योषाधिष्ठोरतेष्टा समे यो युवास्य यजमानस्य वीरो जायतान्निकामे निकामेन पर्जन्यो वर्षतु पर्जन्यो न ओषधेनः पच्यन्ता योगक्षेमो नः कल्पता